अचिन्त्य अमरनित्यरूपः अहं सत्यं सत्यं च सत्यस्वरूपः अहम् अक्लेद्यश्च अदाय अशोषः अहं कृष्णदासः अहं कृष्णदासः। नाहं ब्रह्मा विष्णु च रुद्रवसुवः नाहमादित्यो मरुतः यक्षदेववः नाहं बालः वृद्धश्च नारीपुरुषः अहं कृष्णदासः अहं कृष्णदासः। अहं ब्रह्मा विष्णु च रुद्रवसुवः नाहमादित्यो मरुतः यक्षदेववः नाहं बालः वृद्धश्च नारीपुरुषः अहं कृष्णदासः अहं कृष्णदासः। अहम् अजन्मा व्यमुक्तसत्यः अहं कूटस्थः च पुरुषो नित्यः अहं कृष्णांशः कृष्णदेवस्य अंशः अहं कृष्णदासः अहं कृष्णदासः। अहमेतद्देहश्च न कस्य अङ्गः नाहं कस्य सङ्गश्च नाहम् असङ्गः नाहं पञ्चप्राणः नाहं पञ्चकोशः अहं कृष्णदासः अहं कृष्णदासः। अहं गुणातीतः अहं कालातीतः अहम् आनन्दो शिवस्वरूपो सत्यः अहं चिदानन्दोऽहं कृष्णस्य दासः अहं कृष्णदासः अहं कृष्णदासः। अहं तेन सह एकत्वं सम्बन्धम् अहं तेन सह सम्बन्धं पृथक्म् अहं तद्भेदाभेदश्च अचिन्त्यम् अहं कृष्णदासः अहं कृष्णदासः। अहं विस्मृतवान् मम रूपो शुद्धः अहमाया अनले देहे आबद्धः अहं शतोषतः आशयानि बद्धः अहं कृष्णदासः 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 अहं कृष्णदासः। अहम् अचिन्त्य अमरनित्यरूपः अहं सत्यं सत्यं च सत्यस्वरूपः अहम् अक्लेद्यश्च अदाय अशोषः अहं कृष्णदासः अहं कृष्णदासः। नाहं ब्रह्मा विष्णु च रुद्रवसुवः नाहमादित्यो मरुतः यक्षदेववः नाहं बालः वृद्धश्च नारीपुरुषः अहं कृष्णदासः अहं कृष्णदासः। अहं ब्रह्मा विष्णु च रुद्रवसुवः नाहमादित्यो मरुतः यक्षदेववः नाहं बालः वृद्धश्च नारीपुरुषः अहं कृष्णदासः अहं कृष्णदासः। अहम् अजन्मा व्यमुक्तसत्यः अहं कूटस्थः च पुरुषो नित्यः अहं कृष्णांशः कृष्णदेवस्य अंशः अहं कृष्णदासः अहं कृष्णदासः। अहमेतद्देहश्च न कस्य अङ्गः नाहं कस्य सङ्गश्च नाहम् असङ्गः नाहं पञ्चप्राणः नाहं पञ्चकोशः अहं कृष्णदासः अहं कृष्णदासः। अहं गुणातीतः अहं कालातीतः अहम् आनन्दो शिवस्वरूपो सत्यः
चिदानन्दोऽहं कृष्णस्य दासः अहं कृष्णदासः अहं कृष्णदासः अहं तेन सह एकत्वं सम्बन्धम् अहं तेन सह सम्बन्धं पृथक्म् अहं तद्भेदाभेदश्च अचिन्त्यम् अहं कृष्णदासः अहं कृष्णदासः अहं विस्मृतवान् मम रूपो शुद्धः अहमाया अनले देहे आबद्धः अहं शतोशतः आशयानि बद्धः अहं कृष्णदासः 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 अहम् अचिन्त्यम् अमरनित्यरूपः अहं सत्यं सत्यं च सत्यस्वरूपः अहम् अक्लेद्यश्च अदाय अशोषः अहं कृष्णदासः अहं कृष्णदासः नाहं ब्रह्मा विष्णु च रुद्रवसोवः नाहमादित्यो मरुतः यक्षदेववः नाहं बालः वृद्धश्च नारीपुरुषः अहं कृष्णदासः अहं कृष्णदासः अहं ब्रह्मा विष्णु च रुद्रवसोवः नाहमादित्यो मरुतः यक्षदेववः नाहं बालः वृद्धश्च नारीपुरुषः अहं कृष्णदासः अहं कृष्णदासः अहम् अजन्माव्यमुक्तसत्यः अहं कूटस्थः च पुरुषो नित्यः अहं कृष्णांशः कृष्णदेवस्य अंशः अहं कृष्णदासः अहं कृष्णदासः अहमेतद्देहश्च न कस्य अङ्गः नाहं कस्य सङ्गश्च नाहम् असङ्गः नाहं पञ्चप्राणः नाहं पञ्चकोशः अहं कृष्णदासः अहं कृष्णदासः अहं गुणातीतः अहं कालातीतः अहम् आनन्दो शिवस्वरूपो सत्यः अहं चिदानन्दोऽहं कृष्णस्य दासः अहं कृष्णदासः अहं कृष्णदासः अहं तेन सह एकत्वं सम्बन्धम् अहं तेन सह सम्बन्धं पृथक्म् अहं तद्भेदाभेदश्च अचिन्त्यम् अहं कृष्णदासः अहं कृष्णदासः अहं विस्मृतवान् मम रूपो शुद्धः अहमाया अनले देहे आबद्धः अहं शतोशतः आशयानि बद्धः अहं कृष्णदासः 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 अहम् अचिन्त्यम् अमरनित्यरूपः अहं सत्यं सत्यं च सत्यस्वरूपः अहम् अक्लेद्यश्च अदाय अशोषः अहं कृष्णदासः अहं कृष्णदासः नाहं ब्रह्मा विष्णु च रुद्रवसोवः नाहमादित्यो मरुतः यक्षदेववः नाहं बालः वृद्धश्च नारीपुरुषः अहं कृष्णदासः अहं कृष्णदासः
अहं ब्रह्मा विष्णु च रुद्रवसो वः नाहमादित्यो मरुतः यक्षदेववः नाहं बालः वृद्धश्च नारीपुरुषः अहं कृष्णदासः अहं कृष्णदासः अहं अजन्मा व्यमुक्तसत्यः अहं कूटस्थः च पुरुषो नित्यः अहं कृष्णांशः कृष्णदेवस्य अंशः अहं कृष्णदासः अहं कृष्णदासः अहमेतद्देहश्च न तस्य अङ्गः नाहं तस्य सङ्गश्च नाहम् असङ्गः नाहं पञ्चप्राणः नाहं पञ्चकोशः अहं कृष्णदासः अहं कृष्णदासः अहं गुणातीतः अहं कालातीतः अहं आनन्दो शिवस्वरूपो सत्यः अहं चिदानन्दोऽहं कृष्णस्य दासः अहं कृष्णदासः अहं कृष्णदासः अहं तेन सह एकत्वं सम्बन्धम् अहं तेन सह सम्बन्धं पृथक्म् अहं तद्भेदाभेदश्च अचिन्त्यम् अहं कृष्णदासः अहं कृष्णदासः अहं विस्मृतवान् मम रूपो शुद्धः अहमाया अनले देहे आबद्धः अहं शतोशतः आशयानि बद्धः अहं कृष्णदासः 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 अहं अचिन्त्यः अमरनित्यरूपः अहं सत्यं सत्यस्वरूपः अहम् अक्लेद्यश्च अदार्य अशोषः अहं कृष्णदासः अहं कृष्णदासः नाहं ब्रह्मा विष्णु च रुद्रवसो वः नाहमादित्यो मरुतः यक्षदेववः नाहं बालः वृद्धश्च नारीपुरुषः अहं कृष्णदासः अहं कृष्णदासः अहं ब्रह्मा विष्णु च रुद्रवसो वः नाहमादित्यो मरुतः यक्षदेववः नाहं बालः वृद्धश्च नारीपुरुषः अहं कृष्णदासः अहं कृष्णदासः अहं अजन्मा व्यमुक्तसत्यः अहं कूटस्थः च पुरुषो नित्यः अहं कृष्णांशः कृष्णदेवस्य अंशः अहं कृष्णदासः अहं कृष्णदासः अहमेतद्देहश्च न तस्य अङ्गः नाहं तस्य सङ्गश्च नाहम् असङ्गः नाहं पञ्चप्राणः नाहं पञ्चकोशः अहं कृष्णदासः अहं कृष्णदासः अहं गुणातीतः अहं कालातीतः अहं आनन्दो शिवस्वरूपो सत्यः अहं चिदानन्दोऽहं कृष्णस्य दासः अहं कृष्णदासः अहं कृष्णदासः अहं तेन सह एकत्वं सम्बन्धम् अहं तेन सह सम्बन्धं पृथक्म् अहं तद्भेदाभेदश्च अचिन्त्यम् अहं कृष्णदासः अहं कृष्णदासः अहं विस्मृतवान् मम रूपो शुद्धः अहमाया अनले
देहे आबद्धः अहं शतोषतः आशयानि बद्धः अहं कृष्णदासः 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 अहम् अचिन्त्य अमरनित्यरूपः अहं सत्यं सत्यस्वरूपः अहम् अक्लेद्यश्च अदाय अशोषः अहं कृष्णदासः अहं कृष्णदासः नाहं ब्रह्मा विष्णु च रुद्रवसोवः नाहमादित्यो मरुतः यक्षदेववः नाहं बालः वृद्धश्च नारीपुरुषः अहं कृष्णदासः अहं कृष्णदासः अहं ब्रह्मा विष्णु च रुद्रवसोवः नाहमादित्यो मरुतः यक्षदेववः नाहं बालः वृद्धश्च नारीपुरुषः अहं कृष्णदासः अहं कृष्णदासः अहम् अजन्मा व्यमुक्तसत्यः अहं कूटस्थः च पुरुषो नित्यः अहं कृष्णांशः कृष्णदेवस्य अंशः अहं कृष्णदासः अहं कृष्णदासः अहमेतद्देहश्च न तस्य अङ्गः नाहं तस्य सङ्गश्च नाहम् असङ्गः नाहं पञ्चप्राणः नाहं पञ्चकोशः अहं कृष्णदासः अहं कृष्णदासः अहं गुणातीतः अहं कालातीतः अहम् आनन्दो शिवस्वरूपो सत्यः अहं चिदानन्दो कृष्णस्य दासः अहं कृष्णदासः अहं कृष्णदासः अहं तेन सह एकत्वं सम्बन्धम् अहं तेन सह सम्बन्धं पृथक्म् अहं तद्भेदाभेदश्च अचिन्त्यम् अहं कृष्णदासः अहं कृष्णदासः अहं विस्मृतवान् मम रूपो शुद्धः अहमाया अनले देहे आबद्धः अहं शतोषतः आशयानि बद्धः अहं कृष्णदासः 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 अहम् अचिन्त्यम् अमरनित्यरूपः अहं सत्यं सत्यस्वरूपः अहम् अक्लेद्यश्च अदाय अशोषः अहं कृष्णदासः अहं कृष्णदासः नाहं ब्रह्मा विष्णु च रुद्रवसोवः नाहमादित्यो मरुतः यक्षदेववः नाहं बालः वृद्धश्च नारीपुरुषः अहं कृष्णदासः अहं कृष्णदासः अहं ब्रह्मा विष्णु च रुद्रवसोवः नाहमादित्यो मरुतः यक्षदेववः नाहं बालः वृद्धश्च नारीपुरुषः अहं कृष्णदासः अहं कृष्णदासः अहम् अजन्मा व्यमुक्तसत्यः अहं कूटस्थः च पुरुषो नित्यः अहं कृष्णांशः
अंशः कृष्णदेवस्य अंशः अहं कृष्णदासः अहं कृष्णदासः अहं तत्तेहश्चन कस्य अङ्गः नाहं कस्य सङ्गश्च नाहम् असङ्गः नाहं पञ्चप्राणः नाहं पञ्चकोशः अहं कृष्णदासः अहं कृष्णदासः अहं गुणातीतः अहं कालातीतः अहं आनन्दो शिवस्वरूपो सत्यः अहं चिदानन्दोऽहं कृष्णस्य दासः अहं कृष्णदासः अहं कृष्णदासः अहं तेन सह एकत्वं सम्बन्धम् अहं तेन सह सम्बन्धं पृथक्म् अहं तद्भेदाभेदश्च अचिन्त्यम् अहं कृष्णदासः अहं कृष्णदासः अहं विस्मृतवान् मम रूपो शुद्धः अहमाया अनले देहे आबद्धः अहं शतोशतः आशयानि बद्धः अहं कृष्णदासः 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 अहं कृष्णदासः